ॐ पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वामनुसन्दधामि भगवद्गीते भवद्वेषिणीम् नमोऽस्तु ते व्यासविशालबुद्धे फुल्लारविन्दायतपत्रनेत्र येन त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयप्रदीपः प्रपन्नपारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। भीष्मद्रोणतटा जयद्रथजला गान्धारनीलोपला शल्यग्राहवती कृपेण वहिनी कर्णेन वेलाकुलाम् अश्वत्थामविकर्णघोरमकरा दुर्योधनावर्तिनी स्तोतीर्णा खलु पाण्डवै रणनदी कैवर्तककेशवा पाराशर्यवचः सरोजममलं गीतार्थगन्धोत्कटं नानाख्यानककीसरं हरिकथा सम्बोधनाबोधिताम् लोकै सज्जनघटत्वरै हरः पेपीयमानं मुदा भूयाद्भारतपङ्कजं कलिमल प्रध्वंसि न श्रेयसे। मूकं करोति वाचालं पङ्गं लङ्घयते गिरिं यत्कृपां तमहं वन्दे परमानन्दमाधवम्। नेक्स्ट सर। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः सुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगात् ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुःसुरासुरगणाः देवाय तस्मै नमः। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वां सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः। ॐ अथ सांख्ययोगः। ॐ श्रीपरमात्मने नमः। संजय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणं विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः। श्रीभगवानुवाच कुतस्त्वा कश्मलमिदं विषमे समुपस्थितम् अनार्यजुष्टमत्स्वर्ग्यम् अकीर्तिकरमर्जुन लैभ्यं वास्मघमपात नैतव्युपपद्यते शुद्धं हृदय दौर्बल्यं त्यक्त्वोत्तिष्ठ परन्तप। अर्जुन उवाच कथं भीष्ममहं संख्ये द्रोणं च मधुसूदन इषभिप्रोत योत्स्यामि ऊर्जाः वरिसूदन गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं वैश्वमपीह लोके हत्वार्थकामांस्तु गुरूनिहैव
भुञ्जीय भोगान् रुधिरप्रदिग्धान् न चैतद्विग्मः कदरन्नो गरीयो यद्वा जयेम यदि वा नो जयेयुः यानेव हत्वा न जिजीविषामः तेव स्थिताः प्रमुखे धार्तराष्ट्राः कार्पण्यदोषोपगतः स्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः यच्छ्रेयस्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधि मां त्वां प्रपन्नम् न हि प्रपश्यामि ममामनुद्यात् यच्छोगमुच्छोभणमिन्द्रियाणाम् अवाप्य भूमावसपत्नवृद्धम् राज्यं सुराणामभिचाधिपत्यम् एवमुक्त्वा ऋषिकेशं गुडाकेशः परन्तपः न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः तमुवाच ऋषिकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः अचोष्यान्नवशोचस्त्वं प्रज्ञावादाञ्च भाषसे गतासूश्च नानुशोचन्ति पण्डिताः न त्वेवाहं जातुनासन् न त्वं नेमे जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परं देहिनोऽस्मिन् यथा देहे कौमार यौवनः जरा तथा देहान्तरप्राप्ते धीरस्तत्रतनमुद्यति मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः आगमापायिनो तांसि तिष्ठस्व भारत यं हि न व्यत्यन्ते ये ते पुरुषं पुरुषशर्भः समदुःखसुखं धीरं सोमृत्वाय कल्पते। नासतो विद्यते भावो नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तः त्वनयोस्तत्त्वदर्शिभिः अविनाशि तु तद्विद्धि येन सर्वमिदं ततं विनाशमव्ययस्यास्य न कश्चित् कर्तुमर्हति अन्तवन्त इमे देहा नित्यस्योक्ता शरीरिणः अनाशिनो प्रमेयस्य तस्माद्युध्यस्व भारत येनं वेत्ति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते न जायते म्रियते वा कदाचिन्न नायं भूत्वा भविता वा न भूयः अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे. Today we will start read and follow from 21. Jayasudha, if you can keep yourself unmuted, you can follow. Yes, sir. Veda vinashinam nityam. Veda vinashinam nityam. Ya enamajamavyayam. Veda vinashinam nityam. Ya enamajamavyayam.
वेदाविनाशिनं नित्यं य एनमजमव्ययम् कथं स पुरुषः पार्थ कथं स पुरुषः पार्थ घातयति हन्तिकम् कं घातयति हन्तिकम् कथं स पुरुषः पार्थ घातयति हन्तिकम् कथं स पुरुषः पार्थ कं घातयति हन्तिकम् वासांसि जीर्णानि यथा विहाय वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि नवानि गृह्णाति नरोपराणि वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि अन्यानि संयाति नवानि देहि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि नैनं छिन्दन्ति शस्त्राणि नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः नैनं दहति पावकः नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापो न चैनं क्लेदयन्त्यापो न शोषयति मारुतः न शोषयति मारुतः न चैनं क्लेदयन्त्यापो न शोषयति मारुतः न चैनं क्लेदयन्त्यापो न शोषयति मारुतः अच्छेद्योऽयम् अदाह्योऽयम् अच्छेद्योऽयम् अदाह्योऽयम् रिपीटेड अच्छेद्योऽयम् अदाह्योऽयम् अच्छेद्योऽयम् अदाह्योऽयम् अक्लेद्यो शोष्य एव च अक्लेद्यो शोष्य एव च अक्लेद्यो शोष्य एव च अक्लेद्यो शोष्य एव च अच्छेद्योऽयम् अदाह्योऽयम् अक्लेद्यो शोष्य एव च अच्छेद्योऽयम् अदाह्योऽयम् अक्लेद्यो शोष्य एव च नित्यः सर्वगतस्तानुः नित्यः सर्वगतस्तानुः अचलोऽयं सनातनः अचलोऽयं सनातनः नित्यः सर्वगतस्तानुः अचलोऽयं सनातनः नित्यः सर्वगतस्तानुः अचलोऽयं सनातनः अव्यक्तोऽयम् अचिन्त्योऽयम् अव्यक्तोऽयम् अचिन्त्योऽयम् अविकार्योऽयम
यमुच्यते अविकार्योऽयमुच्यते अविकार्यो यमुच्यते अविकार्योऽयमुच्यते अव्यक्तोऽयम् अचिन्त्योऽयम् अविकार्योऽयमुच्यते अव्यक्तोऽयम् अचिन्त्योऽयम् अविकार्योऽयमुच्यते तस्मादेवं विदित्वैनं तस्मादेवं विदित्वैनं नानुशोषितुमर्हसि नानुशोचितुमर्हसि तस्मादेवं विदित्वैनं नानुशोषितुमर्हसि तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि अथ चैनं नित्यजातम् अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतम् नित्यं वा मन्यसे मृतम् अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतम् अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतम् तथापि त्वं महाबाहो तथापि त्वं महाबाहो नैवं शोषितुमर्हसि नैवं शोचितुमर्हसि तथापि त्वं महाबाहो नैवं शोषितुमर्हसि तथापि त्वं महाबाहो नैवं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्युः जातस्य हि ध्रुवो मृत्युः ध्रुवं जन्म मृतस्य च ध्रुवं जन्म मृतस्य च जातस्य हि ध्रुवो मृत्युः ध्रुवं जन्म मृतस्य च जातस्य हि ध्रुवो मृत्युः ध्रुवं जन्म मृतस्य च तस्मादपरिहार्येते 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 न त्वं शोषितुमर्हसि न त्वं शोचितुमर्हसि तस्मादपरिहार्येते न त्वं शोषितुमर्हसि तस्मादपरिहार्येते न त्वं शोचितुमर्हसि अव्यक्ताधीनि भूतानि अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत व्यक्तमध्यानि भारत अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत निधयान्येव अव्यक्तनिधनान्येव तत्र का परिदेवना तत्र का परिदेवना अव्यक्तनिधनान्येव तत्र का परिदेवना अव्यक्तनिधनान्येव तत्र का परिदेवना आश्चर्यवत् पश्यतु कश्चिदेनम्
आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवत् वदति तथैव चान्यः आश्चर्यवद् वदति तथैव चान्यः आश्चर्यवत् वदति तथैव चान्यः आश्चर्यवद् वदति तथैव चान्यः आश्चर्यवच्चैनमन्यः शृणोति आश्चर्यवच्चैनमन्यः शृणोति आश्चर्यवच्चैनमन्यः शृणोति आश्चर्यवच्चैनमन्यः शृणोति श्रुत्वाप्येनं वेद न चैव कश्चित् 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 देहि नित्यमवद्योऽयं वद्योऽयम् देहि नित्यमवद्योऽयम् देहि नित्यमवद्योऽयम् देहि नित्यमवद्योऽयम् देहे सर्वस्य भारत देहे सर्वस्य भारत देहि नित्यमवद्योऽयम् देहे सर्वस्य भारत देहि नित्यमवद्योऽयम् देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि तस्मात् सर्वाणि भूतानि न त्वं शोषितुमर्हसि न त्वं शोचितुमर्हसि तस्मात् सर्वाणि भूतानि न त्वं शोषितुमर्हसि तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्ममपि चावेक्ष्य स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि न विकम्पितुमर्हसि स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि स्वधर्मस्य न विकम्पितुमर्हसि धर्मादियुत्यात् श्रेयोऽन्यत् धर्मादियुद्धात् श्रेयोऽन्यत् धर्मादियुत्यात् श्रेयोऽन्यत् धर्मार्दियुद्धात् श्रेयोऽन्यत् क्षत्रियस्य न विद्यते क्षत्रियस्य न विद्यते धर्म्यादियुत्यात् श्रेयोऽन्यत् क्षत्रियस्य न विद्यते धर्म्यादियुद्धात् श्रेयोऽन्यत् क्षत्रियस्य न विद्यते यदृच्छया चोपपन्नम् यदृच्छया चोपपन्नम् स्वर्गद्वारमपावृतम् यदृच्छया चोपपन्नम् स्वर्गद्वारमपावृतम् यदृच्छया चोपपन्नम् स्वर्गद्वारमपावृतम् सुखिनः क्षत्रिया पार्थ
सुखिनः क्षत्रिया पार्थ लभन्ते युद्धमीदृशम् लभन्ते युद्धमीदृशम् सुखिनः क्षत्रिया पार्थ लभन्ते युद्धमीदृशम् सुखिनः क्षत्रिया पार्थ लभन्ते युद्धमीदृशम् अत चेत्त्वमिमं धर्म्यम् अत चेत्त्वमिमं धर्म्यं सङ्ग्रामं न करिष्यसि सङ्ग्रामं न करिष्यसि अत चेत्त्वमिमं धर्म्यं सङ्ग्रामं न करिष्यसि अत चेत्त्वमिमं धर्म्यं न करिष्यसि ततः स्वधर्मकीर्तिं च ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि हित्वा पापमवाप्स्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि अकीर्तिं चापि भूतानि अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययाम् कथयिष्यन्ति ते व्ययाम् अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययाम् अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययाम् सम्भावितस्य च कीर्तिः सम्भावितस्य च कीर्तिः मरणादतिरिच्यते मरणादतिरिच्यते सम्भावितस्य च कीर्तिः मरणादतिरिच्यते सम्भावितस्य च कीर्तिः मरणादतिरिच्यते भयाद्रणादु परतम् भयाद्रणादु परतम् मन्स्यन्ते त्वां महारथाः मन्स्यन्ते त्वां महारथाः भयाद्रणादु परतम् मत्स्यन्ते त्वां महारथाः भयाद्रणादु परतं मंस्यन्ते त्वां महारथाः येषां च त्वं बहुमतो येषां च त्वं बहुमतो भूत्वा यास्यसि लोकवम् भूत्वा यास्यसि लाघवम् भूत्वा यास्यसि लाघवम् येषां च त्वं बहुमतो भूत्वा यास्यसि लाघवम् येषां च त्वं बहुमतो भूत्वा यास्यसि लाघवम् ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ Jai Gurudev. Jai Gurudev. Vijay. Thank you, sir. Vijay, didn't I hear? I missed one sloka in between. That is Sarvovadin Nishado Gao Dogda Gopala Nandanaha
Parthovatsa Sudhir Bhokta Dugdam Gita Amrita Mahad. Did you skip it or I missed it? No, in my book it is not there. Sorry.